यतिपञ्चकम्। वेदान्तवाक्येषु सदा रमन्तः, भिक्षान्नमात्रेण च तुष्टिमन्तः, विशोकमन्तः करणे रमन्तः, कौपीनवन्तः खलु भाग्यवन्तः, मूलं तरोः केवलमाश्रयन्तः, पाणिद्वयं भोक्तुममन्तः यन्तः, श्रियं च कन्थामिव कुत्सयन्तः, कौपीनवन्तः खलु भाग्यवन्तः, देहादिभावं परिमार्जयन्तः, आत्मानमात्मन्यवलोकयन्तः, नान्तं न मध्यं न बहिस्मरन्तः, कौपीनवन्तः खलु भाग्यवन्तः, स्वानन्दभावे परितुष्टिमन्तः, संशान्त सर्वेन्द्रियदृष्टिमन्तः, अहर्निशं ब्रह्मणि ये रमन्तः, कौपीनवन्तः खलु भाग्यवन्तः, ब्रह्माक्षरं पावनमुच्चरन्तः, पतिं पशूनां हृदि भावयन्तः, भिक्षाशनादिक्षु परिभ्रमन्तः, कौपीनवन्तः खलु भाग्यवन्तः, कौपीनपञ्चरत्नस्य मननं याति यो नरः, विरक्तिं धर्मविज्ञानं लभते नात्र संशयः। इति श्री शङ्करभगवत्पादविरचितं यतिपञ्चकम्।